ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र अष्टाविंशतितमः पाठः गतपाठः प्रवृत्तः। अस्मिन् अष्टाविंशतितमे पाठे सर्वादौ तत्र पथिमथ्युभुक्षामात् इति यत् सूत्रं तत्सूत्रगतं विशेषं वयं पठितवन्तः। तत्र आत् इत्यनेन पथिन् इत्यादीनां नकारस्य स्थाने अनुनासिकः आकारः न भवति, अपि तु निरनुनासिकः अथवा अननुनासिकः शुद्धः एव आकारः तत्र भवति इति तत्र अस्माभिः पठितं। तस्मिन्नेव सन्दर्भे अयं सर्वादेशः न इति युक्त्या निरासः कृतः। किञ्च भाष्ये अस्मिन् सन्दर्भे किम् उक्तं वर्तते इति कश्चन भाष्यस्थः विचारः व्याख्यात्रा यः उपस्थापितः सः श्रुतः। ततश्च इतोत् सर्वनामस्थाने इति सूत्रम् अस्माभिः पठितं। पथ्यादेः इकारस्य आकारः स्यात् सर्वनामस्थाने परे इति तस्य अर्थः अस्माभिः दृष्टः। ततः नाम पथि आस इत्यवस्थायां यः तत्र इकारः तस्य इकारस्य स्थाने आकारादेशः दृष्टः। अ इति आदेशः पथ आस स अर्थात् सुप्रत्ययस्य सकारः। ततः अग्रिमं कार्यं तत्र थून्थः इति पठितं। तत्र पथिमथोः थस्य पथिमथोः यः थकारः तस्य न्थ इति आदेशः स्यात् सर्वनामस्थाने परे इति तत्र अर्थः दृष्टः। तत्र थकारस्य न्थ इति आदेशे पन्था पन्थानं पन्थानः पन्थानं पन्थानम् इति एतावन्ति रूपाणि सर्वनामस्थाने परतः अस्माभिः साधितानि। शसादौ अचितु इतोपि कश्चन विशेषः तत्र अस्माभिः पठितः, भस्य टेर्लोपः इति। तस्य अर्थः दृष्टः। भसंज्ञकस्य पथ्यादेः टेर्लोपः स्यात् इति। ततः पथिन् शस् इत्यवस्थायां पथिन् अस् इत्यवस्थायां नाम शसः शकारस्य इति संज्ञायाः अनन्तरं तत्र इन् इत्यस्य टेः लोपः एतेन जातः। अतः पथः पथा पथे पथः पथः पथि पथाम् इत्यादीनि रूपाणि अन्यानि साधितानि। हलादिविभक्तौ परतस्तु नकारस्य न लोपः प्रातिपदिकान्तस्य इत्यनेन सूत्रेण नकारलोपः अस्माभिः तत्र दृष्टः। अस्मिन्नेव सन्दर्भे तत्र मथिन् शब्दस्य अपि रूपाणि अस्माभिः तत्र दृष्टानि। पथिन् शब्दस्य यथा रूपाणि तद्वदेव मन्था मन्थानो मन्थानः इत्यादीनि रूपाणि सर्वाणि अपि साधितानि। ऋभुक्षिन् इति यः शब्दः इन्द्रवाचकः
तत्र तु थोन्थः इति एकः विधिः न प्रवर्तते, यतोहि थकारः तत्र नास्ति। अन्यत् अस्माभिः पथिन् इति शब्दस्य विषये यद्यत् पठितं तत्तत् सर्वमपि अत्र प्रवर्तते। अतः तत्र ऋभुक्षाः, ऋभुक्षाणौ, ऋभुक्षाणः इत्यादीनि रूपाणि अपि अस्माभिः तत्र साधितानि, दृष्टानि, उच्चारितानि च। तदनन्तरं गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् अस्माभिः लक्षिताः। तदेव तत्र तद् मथिन् इत्यादि शब्दविषये एव चर्चा आसीत् अन्ते। मथिमथिषु ऋभुक्षिन् शब्दस्तु इन्द्रवाची। तत्र थोन्थः इति वर्जम् आत्वादि भवति। षात् परत्वान्नत्वं च ऋभुक्षाः, ऋभुक्षाणौ इत्यादीनि रूपाणि तत्र अस्माभिः साधितानि। यद्यपि मूले तावत् त्रिसूत्री या अस्माभिः पठिता, नाम पथिमत्रिभुक्षामात् इतोत्सर्वनामस्थाने अपि च थोन्था, तेषां स्पष्टता सम्पन्ना भवति। तथापि अग्रे केचन विचाराः तत्सम्बद्धाः उच्यमानाः वर्तन्ते अग्रे। भस्यटेर्लोपः इति सूत्रस्यापि सम्बन्धः अग्रिमेषु विचारेषु ईषद् तत्र भविष्यति इति एतावान् भागः अस्माभिः गते पाठे पठितः। अयञ्च अस्माकं क्रमे तत्र 28तमः पाठः प्रवृत्तः अभूत्। अधुना हलन्तपुल्लिङ्गप्रकरणस्यास्य 29तमः पाठः अथवा 39 पाठः अस्माकं क्रमे भवति आरब्धः। तत्र मूले साक्षात् अनुक्तः विचारः अपि इदानीम् उच्यमानः वर्तते, परन्तु मूलसम्बद्धः तु नितान्तम् अस्ति। किञ्च उद्ग्रन्थस्य विचारः वर्तते, उद्ग्रन्थे सः विचारः चर्चितः वर्तते। अतः तं विचारम् इदानीं वयम् अग्रे यथामति यथाशक्ति श्रोष्यामः। कथयति यत्तु अत्र पन्थानम् आत्मनः इच्छति पथीयति। पन्थानम् आत्मनः इच्छति इत्यस्मिन् अर्थे रूपं निर्मीयते पथीयति इति। सुपात्मनः क्यच्, पथिन् इति शब्दात् क्यच् प्रत्ययः विधीयते अस्मिन् अर्थे। कस्मिन् अर्थे? पन्थानम् आत्मनः इच्छति, सुबन्तात् अयं प्रत्ययः विधीयते। नामधातुः अत्र सम्पद्यते क्यजन्तः, सनाद्यन्ता धातवः इत्यनेन। सः नाम तन्नामधातुसम्बद्धं प्रकरणम् अस्माभिः अग्रे पठिष्यते। एवं खलु? कथयति नः के इति पदत्वात्, नाम पथिन् क्यच्, क्यचः य अवशिष्यते, पथिन् य इत्यवस्थायां पथिन् इत्यत्र यः नकारः वर्तते तत्र वस्तुतः नकारस्य लोपप्रसङ्गः तु पश्चात् आदौ पथिन् इत्यस्य पदत्वं सम्पाद्यते। तत्र नकारान्तं क्यचि परतः पदसंज्ञकं भवति, भसंज्ञकं न भवति इति तत्र उच्यते नः के इत्यनेन। तर्हि क्यचि परतः पथिन् इत्यस्य पदसंज्ञा भवति। अतः कथयति अग्रे पश्यन्तु, पदत्वात् न लोपः, नाम पथिन् इत्यत्र यः नकारः वर्तते तस्य नकारस्य लोपः भवति। केन? न लोपः प्रातिपदिकान्तस्य इत्यनेन।
एवं खलु। अग्रे कथयति अकृत्सार्वधातुकयोः दीर्घः नाम एतेन दीर्घः भवति। नकारलोपानन्तरं का स्थितिः लब्धा? पथि य अर्थात् क्यचः य अवशिष्यते, अन्ये तु तत्र लुप्यन्ते अनुबन्धादयः। इतसंज्ञकादयः वर्णाः तु ततः गच्छन्ति। य इत्येव अवशिष्यते, यकाराकारसङ्घातरूपः एव तत्र अवशिष्टो भवति। एवं खलु। कथयति अकृतसार्वधातुकयोर्दीर्घः इत्यनेन दीर्घः क्रियते, नाम इकारः यः वर्तते पथि इत्यत्र तस्य दीर्घः भवति। पथि य। अग्रे कथयति सनाद्यन्ताधातवः इति धातुत्वं। क्यच् सनादिषु पठितः वर्तते, अतः सनाद्यन्ताधातवः इत्यनेन सूत्रेण तत्र धातुत्वं भवति। कस्य? पथीय इत्यस्य। पथीय इत्यस्य यथा दीर्घः कृतः अस्ति खलु, अतः पथीय इति वक्तव्यम्। इदानीं नामधातुः एषः सम्पन्नः अथवा सनादिधातुः एषः सम्पन्नः, अतः अग्रे कथयति ततः क्विप्, तदनन्तरं क्विप् भवति, कर्तरि क्विप्। यथा कृधातोः तृच प्रत्ययः कर्तृर्थे क्रियते, एवमेव अयमपि क्विप् तृजर्थे भवति। कृतप्रत्ययः अस्ति, क्विप् च इत्यादिभिः सूत्रैः विधीयते। तद्विधानं तु अस्माभिः कृत्सु अग्रे पठिष्यते। का स्थितिः? तत्र पथीया क्विप्, क्विपः सर्वलोपः भवति। ततः पूर्वम् उच्यमानं वर्तते अल्लोपयलोपौ, नाम पथीया इत्यत्र यः अकारः वर्तते तस्य अल्लोपः नाम अकारस्य लोपः भवति। अतो लोपः यलोपः नाम यकारस्यापि लोपः अत्र भवति। एवं खलु। लोपो विर्वलि। किमवशिष्यते? पथी इति खलु अवशिष्यते। अग्रे कथयति एकदेशविकृतस्य अनन्यत्वात्। एवं किल, नाम प्रकृतेः अल्लोपयलोपानन्तरं पथीय इत्यत्र अन्ते यः अकारः वर्तते तस्योपि लोपं प्राप्नोति। तत्र विद्यमानः यः यकारः वर्तते तस्यापि लोपः भवति। यकारस्य लोपः प्रायः लोपविर्वलि एव इति चिन्तयामि। विशेषः यदि स्यात् सः अग्रे ज्ञास्यते। कश्चन स्त्रीप्रत्ययप्रकरणे, कश्चन च तद्धितेषु विशेषः ज्ञास्यते। अस्तु, सद्यः अलोपयलोपौ इति स्थापयन्तु। अर्थात् य न श्रूयते, नामधातुः यः लब्धः वर्तते पथीय इति, तत्र यः य इति वर्तते सः न श्रूयते, तस्य लोपः जातः। तथापि तत्र उच्यते एकदेशविकृतस्य अनन्यत्वात्, नाम एकदेशविकृतम् अनन्यवत् नाम अन्यवत् न भवति। अतः पथि इति यः अवशिष्टः वर्तते सः पथिन् इति वदेव भवति इति भावः। कथयति पथिमथिद्रुः क्षामात् इति आत्वं। पथि इति अवशिष्टमासीत् खलु, तस्य आत्वं वा न वा। पथि इत्यत्र यः ई वर्तते तस्य स्थाने खलु आत्मेन भाव्यं, यतोहि अलोपोपि जातः यलोपोपि जातः। तर्हि का स्थितिः जाता? पथ आ। अग्रे थोन्थः एतेन थकारस्य स्थाने थ आदेशः। पन्थ आ। कथयति इतोति इति अत्वं तु तप्रकरणान् न भवति। इतोति इत्यनेन अत्वं तु प्रकृते न भवति, नाम पथि इत्यवस्थायां। कुतः? यतः तपरकरणं तत्र कृतं वर्तते। अत्र तु अस्माकं सविधे दीर्घः ईकारः खलु लब्धः। अकृतसार्वधातुकयोः दीर्घः इत्यनेन यदा दीर्घविधानं क्रियते, अतः तत्तु अत्र न भवति। तर्हि का स्थितिः लब्धा? पनथ आपन्था। स विभक्तिकार्यानन्तरं सुप्रत्ययः भवति एव, अतः सस्य ऋत्वविसर्गे सति पन्थाः इति रूपं तत्र सिद्धं भवति। समीचीनम्। अग्रे कथ्यते
एरनेकाचः इति यणं बाधित्वा परत्वान् नित्यत्वात् थोन्थः इति। नाम तत्र पथी एकवचनस्य रूपं तु साधितं खलु, किं पन्थाः द्विवचनस्य विषयः उच्यमानः वर्तते। पथी तत्र मूलतः शब्दः पथी इति खलु अवशिष्टः अलोपयलोपानन्तरं पथीय इति नाम धातुः आसीत् किल, तस्मात् क्विप् कृतः। क्विपि सति अलोपयलोपौ जातौ तर्हि शब्दः कियान् अवशिष्टः पथी इति दीर्घ ईकारान्त इव सः दृश्यमानः वर्तते। तत्रैव इदमुच्यमानं वर्तते एरनेकाचः इति यणं बाधित्वा नाम पथी औ इत्यवस्थायां यः यण अत्र वर्तते प्राप्यमाणः तं प्रबाध्य परत्वान् नित्यत्वात् थोन्थः, परत्वात् नित्यत्वात् च थोन्थः इति आदेशः भवति इति भावः। पथी औ थकारस्य थ इति आदेशः, पनथ ई औ पन्थी औ इति जातम्, एवं खलु। ततः संयोगपूर्वत्वान् न यणम्। नाम प्रकृते संयोगपूर्वकत्वं लभ्यते अन्थ इति, अतः यणं न भवति। नाम एरनेकाचो संयोगपूर्वस्य इत्यस्य प्रवृत्तिः न भवति। तन्तु प्रबाध्य अन्थादेशः प्रवृत्तः। अन्थादेशः यदि वर्तते तर्हि तत्र संयोगे तत्र उत्पन्ने पुनः एरनेकाचो संयोगपूर्वस्य इत्यनेन यण भवितुं नार्हति, एवं खलु। कथयति किन्तु इयमेव, अतः इयङादेश एव अत्र भवति अचिष्णुधातुपूर्वाङ्ग्योर्यङो। कथयति पन्थियौ इति द्विवचने रूपं सिद्धम्। अग्रे उच्यते भस्य टेर् लोपः पथः, पन्थाः पन्थियौ पन्थीयः पन्थियं पन्थियौ एवं रीत्या सुटिपरतः रूपाणि भविष्यन्ति। भस्य अर्थात् शसादौ अचिपरतः। कथयति भस्य टेर् लोपः पथः इत्यादि प्रौढमनोरमा तत्त्वबोधिन्यादौ उक्तं। तत्र पथिन् शस् इत्यवस्थायाम् अनैव पथी अस् इत्यवस्थायां यतः टिलोप तत्र अलोपयलोपौ जातौ भवतः खलु। पथी अस् इत्यवस्थायां टी भागः कः ई अस्ति, तस्य भस्य टेर् लोपः इत्यनेन लोपः भवतु। तदनन्तरं पथ अस् पथस् सस्य ऋत्वे विसर्गति पथः इति रूपं भवति द्वितीयाविभक्तेः बहुवचने। नाम नामधातोः अपि इदं रूपं भवति इति कथयति। इत्यादि प्रौढमनोरमा तत्त्वबोधिन्यादौ उक्तम्। तत्त्वबोधिनीव्याख्याने प्रौढमनोरमा-व्याख्याने च इत्यादि नाम इत्येवं रीत्या तत्र उक्तं वर्तते। कथयति तदेतत् अनुनासिकविधौ सति प्रतिपत्तिलाघवाय अनुनासिकस्य एव उच्चारणे कार्ये तदनुच्चारणाच्छुद्धस्य एव विधानम् इति भाष्यविरोधात् उपेक्ष्यम्, एवं खलु। पथः इति उक्तं खलु बहुवचने, अन्यानि अपि च रूपाणि अस्माभिः साधितानि। अनुनासिकविधौ सति किं कथयति तदेतत् अनुनासिकविधौ सति प्रतिपत्तिलाघवाय अनुनासिकस्य एव उच्चारणे कार्ये तदनुच्चारणात् शुद्धस्य एव विधानम् इति भाष्यविरोधात् उपेक्ष्यम्। तस्य उच्चारणम् अत्र न कृतम् अनुनासिकस्य क्व सूत्रे, अतः अत्र शुद्धः एव उच्चारितः वर्तते इति कृत्वा अनुनासिक उच्चारणस्य आवश्यकत्वे नैव नाम तदनुच्चारणशुद्धस्य एव विधानमिति नाम
तदनुच्चारणात् शुद्धस्य एव विधानमिति। नाम तत्र तादृशस्य अनुनासिकस्य उच्चारणं न दृश्यते सूत्रे इति कृत्वा शुद्धस्य एव विधानं भवति इति भाष्यविरोधात् उपेक्ष्यं। नाम भाष्यविरोधो भवति। अतः एवं रीत्या यानि रूपाणि कल्पितानि वर्तन्ते प्रौढमनोरमायां तत्त्वविदो बोधिन्यां वा अथवा एवं रीत्या इमानि रूपाणि यानि उक्तानि वर्तन्ते क्यचि सति इत्यादीनि तानि न युज्यन्ते, उपेक्ष्यम् इति उक्तम्। एवं खलु। परन्तु प्रकृते पथीयति पन्थाः इति रूपं साधितं खलु अस्माभिः। तस्मिन् क्वापि अस्माभिः अनुनासिकत्वात् नाम अनुनासिकत्वेन तत्र आत्वं विहितं वा न विहितमिति अहं चिन्तयामि। तर्हि कस्य विषये इदम् उच्यमानं वर्तते इति तु द्रष्टव्यं वर्तते। केन? ग्रन्थकारेण, व्याख्यात्रा अथवा तत्र शेखरस्य अयं विचारः भवति। अतः नितान्तं चिन्तनीयः एव स्यात्। अस्तु, पुनः पठामः। भस्यटेर्लोपः इति न पथः इति जातं। नाम एतावत्पर्यन्तम् अस्माभिः यत् किमपि नाम तत्र पन्थाः इति रूपं साधितं, तदनन्तरं पन्थीयौ पन्थीयः, पन्थीयं पन्थीयौ इत्यादीनि यानि रूपाणि साधितानि प्रकृते सनाद्यन्तात् धातुम् उत्पाद्य इमानि यानि रूपाणि अस्माभिः पठितानि तद्विषये एव खलु उच्यमानं वर्तते। नाम भस्यटेर्लोपः इति च उक्तं बहुवचने, तत्र पथः इति रूपं साधितं। तदेव कथितं। नाम तदेतद् अनुनासिकविधौ सति प्रतिपत्तिलाघवाय अनुनासिकस्य एव उच्चारणे कार्ये तदनुच्चारणात् शुद्धस्य एव विधानमिति भाष्यविरोधाद् उपेक्ष्यम्। शुद्धस्य एव विधानम् अस्ति, अस्तु, परन्तु एतावता यानि रूपाणि साधितानि तत्र अशुद्धस्य विधानं क्व दृष्टम् अस्माभिः? पन्थाः इति एकवचने यद् रूपं साधितं तत्र कस्य स्थाने आत्वं विहितम् इति स्मरन्ति वा? एकदेशविकृतस्य अनन्यत्वात् पथिमथि इति यणं बाधित्वा परत्वान् नित्यत्वाच्च थोन् नैव किं वदति पथिमथि इति आत्वम् इत्युक्तम्। एकदेशविकृतस्य अनन्यत्वात् पथिमथि इति आत्वम्। नाम तत्र पथि इति आसीत् खलु नामधातु, तस्य यः ईकारः, तस्य ईकारस्य स्थाने अस्माभिः आत्वं विहितं वर्तते। एवं किल? तर्हि कथयति शुद्धस्य एव विधानं, नाम आकारः यः शुद्धः वर्तते तस्य एव विधानं वर्तते। तर्हि अत्रापि ईकारस्य स्थाने शुद्धस्य एव आकारस्य खलु अस्माभिः विधानं कृतं वर्तते। अस्तु, अग्रे पश्यामः। पथीयतेः क्विपिः कदाचित् अत्र समाधानं लभ्येत अग्रे यत् कथयन्नस्ति। पथीयतेः क्विपि नाम पथीय धातुः यः नामधातुः अस्ति तस्मात् क्विपि परतः ईकारस्य शुद्धाकारार्थं नाम ईकारस्य स्थाने शुद्धः आकारः यः वर्तते तदर्थं तथैव खलु अस्माभिः विहितः। अनुनासिक अनुच्चारणस्य आवश्यकत्वे तदसङ्गतिः स्पष्टैव। नाम तत्र ईकारस्य शुद्धाकारार्थं नाम शुद्धस्य आकारस्य विधानार्थं ईकारस्य शुद्धाकारार्थम् अनुनासिक अनुच्चारणस्य आवश्यकत्वे अनुनासिकस्य अनुच्चारणस्य नाम अनुनासिकस्य अनुच्चारणं न उच्चारणम् अनुच्चारणम् आवश्यकत्वे नाम तस्य आवश्यकत्वं भवति तदसङ्गतिः स्पष्टैव। अत्र अहं यावद् गृहीतवान् तद् वदामि। भाष्ये तु नकारस्य स्थाने
शुद्धः एव आकारः भवतु इति प्रतिपादितं वर्तते। नाम पथिर्भुक्षामात् इत्यादिषु। प्रकृते तु नाम तत्र तद्वचनं कुतः वक्तुम् आपतितं? यतोहि तद्वचनं नकारस्य स्थानसाम्यात् अनुनासिकः न प्राप्तः स्यात् एतदर्थं भाष्ये अपि सिद्धान्तितम् अस्माभिः कौमुद्याम् आकारप्रश्लेषसामर्थ्यात् वा तत् प्रतिपादितं स्यात्। सम्यक्। परन्तु सः सिद्धान्तः तु अनुनासिकः न प्राप्नुयात् एतदर्थं खलु। पथि इत्यस्य स्थाने तु नामधातुः यः पथीय इति आसीत् खलु, यकारस्य तु नाम यकाराकारयोः तु लोपः कृतः। यलोपालोपौ अलोपयलोपौ अल्लोपयलोपौ इति उक्त्वा तत्र अतो लोपः लोपो यर्वलि इत्यादिकं किमपि। तदनन्तरं पथि इति यः वर्तते तत्र विद्यमानः यः ईकारः सः तु अनुनासिकः नास्ति खलु। एकदेशविकृतम् अनन्यवत् इति कथयामः, परन्तु नकारः विकृतश्चेत् अयम् ईकारः अनुनासिकः एव भवति इति वक्तुं न शक्यते। आम्, पथिन् शब्दवत् इदम् अस्ति इति अङ्गीकुर्मः, परन्तु पथिन् शब्दः किं सर्वोपि अनुनासिको वा? न खलु। पथिन् शब्दवत् इति अङ्गीकर्तुं शक्यते एकदेशविकृतन्यायं पुरस्कृत्य। तर्हि प्रकृते ईकारस्य आत्वार्थं तत्र यः सिद्धान्तः प्रतिपादितः भाष्ये अथवा अत्र कौमुद्याम् आकारप्रश्लेषानन्तरम् प्रश्लेषद्वारा सः ईकारस्य निरनुनासिकः आकारः भवतु एतदर्थं न कृतः वर्तते। परन्तु पथिन् इत्यत्र यः नकारः वर्तते तस्य नकारस्य स्थाने अनुनासिकः आकारः न भवतु एतदर्थं सः सिद्धान्तः आविष्कृतः वर्तते। यदि अत्रापि आत्वं स्यात् पथि इत्यत्र ईकारस्य यः ईकारः अनुनासिकः नास्ति अपि, तर्हि भाष्ये यः सिद्धान्तः उक्तः वर्तते तस्य सिद्धान्तस्य असङ्गतिः खलु स्यात् इति नागेशभट्टः कथयति। एवं खलु। यथा अत्र तु अनुनासिकः अस्ति आदौ एव वर्णः, तस्य स्थाने निरनुनासिकेन भाव्यम् इति कृत्वा भाष्ये या युक्तिः उक्ता सा युक्तिः प्रतिपादनीया अथवा प्रश्लेषः कर्तव्यः इत्यस्य अपेक्षा एव नास्ति खलु। अतः विशेषेण नकारस्य स्थाने अनुनासिकभूतः यः नकारः वर्तते निरनुनासिकः आकारः शुद्धः एव भवतु इति एतदर्थं यः सिद्धान्तः उक्तः सः सिद्धान्तः एतं विषयं ज्ञापयति यत् प्रकृते नकारस्य स्थाने एव आकारः भवति एकदेशविकृतमनन्यवत् इति न्यायं पुरस्कृत्य पथि इत्यादिषु ईकारस्य स्थाने अपि इदम् आत्वं न भवति। अन्यथा सः सिद्धान्तः तस्य सिद्धान्तस्य प्रतिपादितस्य असङ्गतिः खलु स्यात् अथवा आकारप्रश्लेषोऽपि व्यर्थः खलु स्यात्। यदि आदौ एव यः निरनुनासिकः नास्ति तस्य स्थाने निरनुनासिकः भवतु इति विधानकरणम् असङ्गतं खलु स्यात्। अतः भाष्यस्य असङ्गतिः स्पष्टता स्यात् तदसङ्गतिः स्पष्टैव नाम भाष्यस्य असङ्गतिः अत्र स्फुटतयैव ज्ञायमाना अस्ति भोः। अतः भाष्ये एतादृशी विवक्षा एव न कृता वर्तते। अतः भाष्यविरोधः अत्र एतादृशदुष्टसिद्धान्तस्य प्रतिपादने वर्तते। अतः इदं प्रौढमनोरमायाम् अर्थात् कौमुदीग्रन्थस्य तत्र स्वोपज्ञव्याख्याता यः वर्तते स्वयं यस्य प्रौढव्याख्यां कृतवान् भट्टोजिदीक्षितः तत्र अयं यः विचारः सः उपेक्षणीयः भाष्यविरुद्धः सः विचारः वर्तते। अथवा तत्त्वबोधिनीकारः अत्रैव पठ्यते खलु अस्माभिः। नाम एतद् पुस्तकं यदि भवताम् अस्ति हस्ते टीकाद्वयोपेतं तर्हि तत्रैव पठ्यते खलु तत्त्वबोधिनी अपि। तत्र भवन्तः एतं मतं
पठितुं शक्नुवन्ति। तत्रापि उक्तम् अस्ति। पश्यन्तु तत्त्वबोधिनी तस्मिन्नेव अग्रे पृष्ठे वर्तते। पश्यन्तु अत्रेदं बोध्यं पन्थानम् आत्मनः इच्छति पथीयति ततः क्विब अल्लोपयलोपो एकदेशविकृतस्य अनन्यत्वात् पथिमथि इति आत्मन्थोऽन्तः पन्थाः इतो सर्वनामस्थाने इत्यत्वं न भवति इति तप्रकरणत्वात् न पन्थाः इति साधितम् एकं वाक्यं तत्र सम्पन्नं तत्सर्वम् आत्वादिविधानं कृत्वा थोन्तः इति कृत्वा जातं। तदनन्तरम् इतो सर्वनामस्थाने इत्यत्वं न भवति इति तप्रकरणात् एरनेकाचो इति यणं बाधित्वा परत्वा नित्यत्वात् थोन्तः इति संयोगो पूर्वान्नयण् पन्थ्यौ पन्थिनः पन्थ्यौ वस्य टेर्लोपः इत्यादि इत्यादि। सम्यक् तत्त्वबोधिन्यामपि उक्तं। तत्त्वबोधिनीकारः तु प्रौढमनोरमाम् आश्रित्य प्रवर्तते, अतः सः प्रौढमनोरमां स्वीकृत्य तथा तत्र तें कापि पेस्ट् कृत्वा अत्र उक्तवान्। तत्त्वबोधिन्यां 50 वा 60% कापि पेस्ट् अस्ति प्रौढमनोरमाग्रन्थस्य। भवन्तः कदाचित् रिक्तकाले पश्यन्तु किञ्चिदिव अतिरिक्तं लिखति एषः, अन्यत् सर्वं प्रौढमनोरमाम् अत्र स्थापितवान् अस्ति। बालमनोरमा तथा नास्ति। बालमनोरमां शब्देन्दुशेखरम् आश्रयते सत्यं, तत्र शब्देन्दुशेखरानुसारी अस्य व्याख्यानं न भवति इति वक्तुं न शक्नुमः, यतः साक्षात् सः स्वयमेव नामग्राहम् उल्लेखं करोति। एवं खलु? तथापि सः किञ्चित् आदौ बालस्तरम् उद्दिश्य अपि कथयति। पुनः बालानां प्रौढविषयेषु यथा प्रवेशः स्यात् तथापि सः तस्य यत्नः भवति, प्रयत्नः भवति। सम्यक्। अतः भोः तत्त्वबोधिन्यां तत्र ज्ञानेन्द्रसरस्वतीमहोदयेन अथवा भट्टोजीदीक्षितेन प्रौढमनोरमायां यदुक्तं तद् भाष्यविरोधत्वात् उपेक्ष्यं, तद् भाष्येन उक्तं वर्तते, अपि तु विरोधः अपि वर्तते इति। भाष्यविरोधात्, एवं खलु? अग्रे कथयति तस्मात् पथीयतेः क्विपः अनाभिधानमेव उचितम् इति शब्देन्दुशेखरे स्पष्टं। भोः एतादृशप्रयोगानाम् अथवा पथीय इति धातोः क्विपि सति प्रयोगः अथवा अभिधानं भवति। अभिधानं नाम प्रयोगः कथितम् अनभिधानमेव, अभिधानमेव इति न, अनभिधानं नाम विधानं न, अभिधानं न भवतु, नाम एतादृशाः प्रयोगाः एव न भवन्ति इत्येव वक्तुम् उचितम् इति शब्देन्दुशेखरग्रन्थे ग्रन्थकारेण स्फुटीकृतं वर्तते इति भावः। सम्यक्। तर्हि अयं विचारः यत्तु इत्यतः आरभ्य प्रौढमनोरमा खण्डनपरः तत्त्वबोधिनी ग्रन्थखण्डनपरश्च तत्र भाष्ये नोक्तः विरोधस्तत्र दृश्यते इति कृत्वा इदं कार्यम् उभयमपि नागेशेन खण्डितं वर्तते। उपेक्षा एव करणीया इत्येव उक्तं वर्तते। अस्तु, अत्र कश्चन नाम पथिन् शब्दविषये अस्माकं पूर्णतया परिचयः जातः वर्तते, तस्य कथं सिद्धिः भवति, अतः छात्राणां कृते अथवा अध्येतॄणां कृते किञ्चित् मया उच्यते यदि ते अवगमिष्यन्ति। प्रौढमनोरमादिग्रन्थानाम् अपि प्रमादाः सन्ति अथवा तैरपि भाष्यं सम्यक् तया नावगतं वर्तते इत्यपि अग्रे विद्वत्सु काचित् अवधारणा वर्तते। अवधारणा न प्रबलं प्रतिपादयन्ति। नागेशस्तु सम्यक् खण्डयति। भट्टोजीदीक्षितेन सम्यक्तया भाष्यं न परिशीलितम् इति एतादृशस्थलानि दृष्ट्वा ज्ञायते। तथापि न परिशीलितम् इति तु न वदामः, परन्तु कदाचित् अतिरिक्तप्रयत्नः यदा क्रियमाणः भवति केनचन मानवेन तदा एतादृशानि स्खालित्यानि स्वाभाविकानि भवन्ति। इतोपि अस्य स्खालित्यस्य अवगमनाय तु भवन्तः नागेशं
नागेशग्रन्थं शब्देन्दुशेखरं पुरतः संस्थाप्य महाभाष्यमपि यदि पश्यन्ति पठन्ति तदा तत्र स्पष्टता जायते। समीचीनं। ततः अग्रे उच्यते प्रसङ्गादाः स्त्रियामिति। मूले अवलोक्यतां स्त्रियां किमुक्तं मूले समग्रं वाक्यं कथमस्ति? स्त्रियां नान्तलक्षणे ङीपि भत्वा टिलोपः सुपथी सुमथी नगरी। सुपथी इति रूपं स्त्रीलिङ्गे साधितं वर्तते। कथयति स्त्रियाम् इति अग्रे पश्यन्तु। नाम सुपथी इत्यस्य रूपस्य विग्रहादिकं सर्वं कृत्वा कथयन् अस्ति अग्रे। किं कथयति पश्यन्तु। सु अर्थात् शोभना, शोभनार्थे सु इति प्रादिः प्रयुक्तः वर्तते। सुशोभनः पन्थाः अस्याः इति बहुव्रीहिः। कथयति ऋन्नेभ्यो ङीप् इति ङीप् इत्यनेन ङीप् इति प्रत्ययो भवति। इदञ्च सूत्रम् अस्माभिः पूर्वं क्षन्तव्यः अजन्तस्त्रीलिङ्गप्रकरणे पठितम् आसीत्, भवन्तः स्मरेयुः। अजन्त वा हलन्त वा इति नैव, ऋकारान्तस्त्रीलिङ्गपठनवेलायां ऋन्नेभ्यो ङीप् इति। अस्तु, कथयति ऋन्नेभ्यो ङीप् इति ङीप्। का स्थितिः जाता? सुपथिन् ङी। अग्रे कथयति भस्यटेर्लोपः इति इनो लोपः। भस्यटेर्लोपः सूत्रम् अस्माभिः पठितं खलु। अतः तेन इनः लोपः भवति, नाम टेः लोपः भवति। किमवशिष्यते? सुपथ ई, तदेव कथयति सुपथी, तदेव सुप्रत्ययः आयाति, तस्य हल्यादिना लोपः भवति। हल्याभ्यो दीर्घात् सुदिस्य वृक्तं हल्, अतः सुपथी इति रूपं तत्र सिद्धं भवति। नदी शब्दवत् रूपाणि भविष्यन्ति। सुपथी, सुपथ्यौ, सुपथ्यः। अग्रे कथयति ऋक्पूरब्धूः इत्यप्तुना। ऋक्पूरब्धूः पथामानक्षि इत्यनेन समासान्तप्रत्ययस्तु न। इत्यप्तुना अप् इति कथयति। ऋक्पूरब्धूः पथामानक्षे इत्यनेन अ इत्येव खलु प्रत्ययः विधीयते, न तु अप् इति स्मरामि। तथापि द्रष्टव्यम् एकवारम्। आं, तत्र उच्यते अप्रत्ययः अन्तावयवः अक्षेयाधूस्तदन्तस्य तु न। सत्यं, प्रकृते अप् इति प्रत्ययः न अप्रत्ययः भवति। एवं किल? तर्हि एषः किं वदन् अस्ति? ऋक्पूरब्धु इति अप्तु न, वस्तुतः इति अप्रत्ययस्तु न इति वा वक्तव्यं। यतः तेन सूत्रेण ऋक्पूरब्धु इत्यनेन अप् प्रत्ययः न विधीयते। अथवा इत्यस्तु न इति वा वक्तव्यम्। इति अह तु न। कुतः? अस्तु, तत्सूत्रमग्रे पठिष्यते, भवन्तः अपि स्पष्टीकरणं प्राप्स्यन्ते। कुतः न पूजनात् इति निषेधात्। अयं निषेधोऽपि अग्रे एव पठिष्यते समासान्त, नाम समासप्रपञ्चनवेलायां। नाम अयं निषेधः अस्ति भोः, अतः ऋक्पूरब्धुः इति समासान्तः अत्र न भवति। क्व? सुपथी इत्यत्र कथयति न चैवमपि न पूजनात् इति निषेधस्य शचः प्रागेव प्रवृत्तेर्वक्ष्यमाणत्वात्। शच् प्रत्ययः तत्र समासान्तेषु पठिष्यते।
बहुव्रीहौ सख्यक्षणोः स्वाङ्गात् शच इति अग्रे पठिष्यते। ततः पूर्वमेव पञ्चमाध्यायस्य चतुर्थे पादे भवति समासान्तप्रकरणं। कथयति इति निषेधस्य किं तत्र किं वक्तुमारब्धम् न च इत्यनेन, नाम न च एवमपि न पूजनात् इति निषेधस्य शचः प्रागेव प्रवृत्तेः वक्ष्यमाणत्वात्। इनः स्त्रियामिति कब्दुर्वार एव इति वाच्यम्। इनः स्त्रियाम् इत्यनेन कप् प्रत्ययः तु भवितुमर्हत्येव किल। इन्नन्तः शब्दः अत्र वर्तते यस्मात् ङी प्रत्ययः विहितः, अतः अत्र समासान्तः कप् प्रत्ययः भवतु अथवा भवितुमर्हति इति न वाच्यं। कुतः न वाच्यं? कथयति योरनाकौ इत्यत्र सुपथीति भाष्यप्रयोगेण तस्य अनित्यत्वज्ञापनात्। नाम योरनाकौ इत्यत्र सूत्रे योरनाकौ इति सूत्रे भाष्ये सुपथी इति प्रयोगः कृतः वर्तते। यदि तत्र इनस्त्रियाम् इत्यनेन समासान्तः कप् प्रत्ययः नित्यतया प्रवर्तते स्म, तर्हि भाष्यकारः सुपथी इति प्रयोगं न करोति स्म। अत्रापि समासान्तप्रत्ययः यः भवति तस्य समासान्तप्रत्ययस्य प्रयोगं करोति स्म। एवं खलु। अतः सः कप् भवत्येव इति नास्ति। भाष्ये सुपथी इति प्रयोगसामर्थ्यात् तस्य अनित्यत्वं भवति। अग्रे पुनः उच्यते न च लिङ्गविशिष्टपरिभाषया एवं खलु। लिङ्गविशिष्टपरिभाषा नाम प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणं। लिङ्गविशिष्टपरिभाषया पथिमथि इति आत्वं थोन्थश्च कुतोने इति वाच्यं। नाम पथिमत्रुवक्षामात् इत्यनेन आत्वं थोन्थः इति च कुतो न भवति। कुतः? पुल्लिङ्गे सः तद्विधानं बहुभिः कृतं, तर्हि अधुना स्त्रीलिङ्गे अपि भवितुमर्हति। कुतः? प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणं। कथयति विभक्तौ लिङ्गविशिष्टाग्रहात्। नाम तथा वक्तुं न शक्यते। कुतः? विभक्तौ परतः प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणमिति न प्रवर्तते, निषेधः उक्तः वर्तते। एवं खलु। अग्रे कथयति सुमथीति स्त्रीलिङ्गे कथयति सुशोभनः मन्थः यस्याः इति विग्रहः। एवं रीत्या विग्रहः तत्र उच्यमानः वर्तते। ङीबादिपूर्वत् नाम प्रकृते ङी प्रत्ययः नान्तलक्षणं ङीपि यः वर्तते, अपि च भस्य टेर्लोपः इत्यनेन टेः यः च लोपः वर्तते, तत्सर्वं प्राग्वदेव सिद्ध्यति। अतः सुमथी इत्यपि तत्र उदाहरणं स्त्रीलिङ्गे भवति इति। एवं खलु। सुपथी इत्यत्र मम सविधे यत् पुस्तकमस्ति तस्य पुस्तकस्य सम्पादकः किञ्चित् कथयति। किं कथयति? सुमथी इति पाठः अन्यत्र कौमुदीपुस्तकेषु न लभ्यते, न च नगरीविशेषणमिदं स्वारस्येन उपपद्यते। नगरीविशेषणमपि इदं नास्ति, अपि च अन्यत्र कौमुदीपुस्तकेषु अयं पाठः न लभ्यते इत्यपि अस्ति। एवं किल। ततः पथिमत्रिभुक्षामात् इत्यत्र ऋभुक्षिन् इत्यपि कश्चन एकः अपरः शब्दः यस्य च विषये किं कथयन्नस्ति, स्त्रीलिङ्गे रूपं भवति वा अथवा कीदृशं भवति इति किम् अग्रे उच्यते तत् पश्यामः। इङ्गितं करोति व्याख्याता अनृभुक्षीसेनेति। मूले पश्यन्तु अनृभुक्षीसेन स्त्रीलिङ्गे अपि रूपं तत्र साधितं दृश्यते। एवं खलु। कथयति अविद्यमानः ऋभुक्षा यस्याः इति विग्रहः। ऋभुक्षाः अर्थात् इन्द्रः, स्वामी इति वा। नाम अत्र बहुव्रीहि समासः भवति।
नयोस्त्यर्थानां वाच्यवाचोत्तरपदलोपः कथयन्नस्ति व्याख्याता अग्रे इङ्गितं कुर्वन्नस्ति नयोस्त्यर्थानां वाच्यवाचोत्तरपदलोपः इति समासः नाम अनेन अत्र समासो भवति सम्यक् ऋभुक्षाः स्वामी वस्तुतः मूले तु तत्र अनृभुक्षीसेना इत्युक्तं खलु स्त्रीलिङ्गे अनृभुक्षीसेना इति उदाहरणम् एवं किल ऋभुक्षाः स्वामी इति तु पुल्लिङ्गे विद्यमानम् उदाहरणं व्याख्यात्रा उक्तं वर्तते तत्र सम्पादकः कथयति ऋभुक्षाः स्वामी इति पाठः क्वचिन्नास्ति न अयं पाठः क्वचित् नापि दृश्यते व्याख्याता सम्पादकः मम हस्ते यत् पुस्तकं वर्तते तस्य सम्पादकः एवं कथयन् अस्ति एवं रीत्या तु पाठः क्वचित् नापि दृश्यते इति भावः एवं किल ततः तर्हि किमर्थं ऋभुक्षाः स्वामी इति अत्र उक्तं यतोहि ऋभुक्षाः इति रूपं तु पूर्वं व्याख्यातमेव वर्तते खलु वा न वा तस्य तु व्याख्यानं कृतमेव अस्ति तथापि अत्र ऋभुक्षाः स्वामी इति व्याख्यात्रा यद् उच्यते सः पाठः क्वचित् नास्ति इति पाठस्य सम्पादकः अपि कथयन् अस्ति तस्य प्रयोजनमपि न भवति खलु प्रकृते आगत्य यतः स्त्रीलिङ्गस्य प्रसङ्गः प्रचलति अनृभुक्षीसेना इति च उक्तं वर्तते मूले तर्हि पुल्लिङ्गे यद्रूपमस्ति तस्य अत्र आगत्य वक्तव्यस्य अपेक्षा का आम् ऋभुक्षाः इति यत् पूर्वमुक्तं ऋभुक्षा ऋभुक्षन् शब्दस्तु इन्द्रवाची तत्रैव ऋभुक्षाः स्वामी इति वा वक्तुं शक्यते स्म अथवा ऋभुक्षिन् इति खलु शब्दः अस्ति आम् नैव स्त्रीलिङ्गे ऋभुक्षाः इति न सिद्ध्येत् सिद्ध्यति चेदपि स्वामी इति न वदेत् व्याख्याता स्वामिनी इति वदेत् परन्तु स्त्रीलिङ्गस्य अयं विषयः नास्ति स्त्रीलिङ्गे तु ऋभुक्षी अनृभुक्षी इति रूपं यत् अस्माभिः साधितं तदेव अत्र अवगन्तव्यं सेना इति विशेषणे परतः अथवा इति सेना इति विशेष्ये सति सेना इति तु विशेष्यं ऋभुक्षी अनृभुक्षी इति तत्र विशेषणं भवति तादृशी सेना यस्याः ऋभुक्षाः अर्थात् इन्द्रः नास्ति इति भावः व्याख्यात्रा अत्र स्पष्टतार्थम् उक्तम् इति भाति ऋभुक्षाः स्वामी अनृभुक्षिसेना अर्थात् तत्र इन्द्रार्थः स्वीकर्तव्यः वा कीदृशः अर्थः इति चेत् इन्द्रार्थः स्वीकर्तुं शक्यते परन्तु तस्य अर्थः ईषद् भिन्नः इन्द्रः प्रकृतस्वाम्यर्थे प्रयुज्यते इति भावः स्वामिनः अर्थे इन्द्रशब्दः अत्र प्रयुज्यते इति इत्यस्ति इति तत्र कश्चन विशेषः नाम स्त्रीलिङ्गे अपि रूपाणि भवन्ति इत्येतस्मिन् विषये अत्र उक्तः अधुना अग्रे किमुच्यमानं वर्तते तत् पश्यामः अग्रे कथयति अथ सुशोभनः पन्थः अस्य वनस्य नपुंसकलिङ्गे चर्चा क्रियमाणा अस्ति अधुना अथ सुशोभनः सु अर्थात् शोभनः शोभनार्थे सु इति प्रयुज्यते पन्थाः अस्य वनस्य नाम अस्य वनस्य पन्थाः उत्तमः वर्तते सुन्दरः शोभनः च वर्तते इति बहुव्रीहौ सुपथिन् शब्दात् नपुंसकात् नाम नपुंसकलिङ्गे विद्यमानः यः सुपथिन् शब्दः वर्तते तस्मात् एवं खलु स्वमोर्नपुंसकात् इति सोर्लुकि एवं खलु मूलशब्दः कः सुपथिन् इति वर्तते एवं खलु नपुंसकलिङ्गे तत्र सुप्रत्ययः भवति प्रथमविभक्तेः एकवचने द्वितीयाविभक्तेः एकवचने अं प्रत्ययः भवति परन्तु अत्र प्रथमविभक्तेः एकवचनविषये एव सद्यः उच्यमानं वर्तते इति सोर्लुकि नाम सोर्लुक् भवति कथयति प्रत्ययलक्षणम् आश्रित्य प्रत्ययलोपे प्रत्ययलक्षणम् इति प्रत्ययलक्षणम् आश्रित्य
सुपरत्वसत्वात् सुपर्गत्वं लभ्यते। पथिमथि इति आत्वम् आशङ्क्य आह, नाम प्रकृते पथिमथ्रुक्षमादित्यनेन सूत्रेण आत्वं स्यात् खलु वा न वा, सुपथिन् इत्यत्रापि खलु। शोभनः पन्थाः अस्य वनस्य, तत्र शोभनसु पथिनसु इति अलौकिकविग्रहः भवति, ततः तत्र समासः भवति, प्रातिपदिकसंज्ञा भवति, सुब्लुक् भवति, तदनन्तरं प्रत्ययलक्षणत्वम् आश्रित्य नाम अन्तर्विवर्तिनी विभक्तिः या तत्र लुप्ता भवति समासप्रक्रियायां, ताम् आश्रित्य नाम तां पुरस्कृत्य आत्वं नपुंसकत्वं च। आम्, तर्हि उक्तं खलु मूले आत्वं नपुंसकेन भवतः इति। पथिमथ्रुक्षामात् इत्यनेन सूत्रेण आत्वं यत् प्राप्तं तत् नपुंसकलिङ्गे न भवति। कुतः न भवति? तत्र उक्तं न लुमताङ्गस्य इति प्रत्ययलक्षणनिषेधात्। न लुमताङ्गस्य लुमता लुप्ते सति प्रत्ययलक्षणत्वं न भवति इति खलु उच्यते। अतः आत्वम् अपि न भवति। आत्वं यदि न भवति तर्हि किं भवति? तर्हि सुपथिन् इति तथैव खलु तिष्ठति। सुपथिन् वनं, सुपथिन् वनम् इत्यवस्थायां तदेव न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः भवति। सुपथिवनम् इत्येव अवशिष्यते तत्र इति भावः। एवं खलु। एवं किल अन्यानि अपि रूपाणि अत्र तदेव सुपथिन् इति नान्तत्वम् आदाय अस्माभिः द्रष्टुं शक्यानि। नपुंसकलिङ्गस्य अयं विषयः भवति। इतोपि हलन्तनपुंसकलिङ्गानां विषये कथं रूपाणि भवन्ति इत्येतस्मिन् विषये वयं विस्तरेण अग्रे पठिष्यामः। सम्यक्। ततः अग्रे उच्यते सम्बुद्धौ इति। नाम तत्र नपुंसकलिङ्गे तु सुपथि इति साधितम्, अपि च हलन्तपुल्लिङ्गप्रकरणमिदं पठितं वर्तते इति भवन्तः जानीयुः। परन्तु एतेषां नपुंसकलिङ्गविषयाणां चर्चा कुतः आरब्धा इति चेत् भवन्तः तत्र दृष्टवन्तः अपि यदा अस्य विचारस्य आरम्भः कृतः प्रसङ्गादाः इत्युक्तं। नाम प्रसङ्गवशादिदमुच्यते। यद्यपि नपुंसकलिङ्गस्य व्यवस्थाप्रतिपादनं तु अत्रत्यः मुख्यः विषयः नास्ति इति वयं जानीमः एव। सम्यक्। सम्बुद्धौ तत्र व्यवस्थां कथयति। तत्र सम्बुद्ध्यर्थं किञ्चन वार्तिकम् अस्ति पठ्यमानं। किमुच्यते तत् पश्यामः। आत्वं नैव सम्बुद्धौ नपुंसकानां न लोपो वाच्यः इति। न लोपः वा वाच्यः इत्यपि वर्तते। नाम सम्बुद्धौ नाम सम्बुद्धिः एकवचनं सम्बुद्धिः इत्यनेन सम्बुद्धिर्नाम का इत्यपि वयं जानीमः एव। नपुंसकानां नाम नपुंसकलिङ्गे विद्यमानाः सन्ति ये शब्दाः न लोपो वा वाच्यः, ते यदि नकारान्ताः वर्तन्ते तर्हि तेषां नकारस्य लोपः विकल्पेन वक्तव्यः इति भावः। अग्रे कथयति व्याख्याता। यद्यपि भाष्ये नपुंसकानाम् इत्येव पठितम्, एवं खलु। नपुंसकानां तावत् सम्बुद्धौ नपुंसकानां न लोपः वा वक्तव्यः इति नास्ति। अग्रे कथयति। अस्तु, नाम तर्हि यदि नास्ति तर्हि मूले कथमुक्तं? न लोपो वा वाच्यः इति भाष्यवार्तिकम् अतिक्राम्य कुतः उक्तम् इति चेत् तत्र उच्यते। तथापि इत्यतः पश्यन्तु। हे चर्मन् हे चर्म इति भाष्ये सम्बुद्धौ एव उदाहृतत्वात् तन्मात्रविषयत्वम् अस्य इति भावः। प्रकृते सम्बुद्धौ नपुंसकानां न लोपो वाच्यः। तत्र द्विधा उदाहरणं दृश्यते। हे चर्मन् हे चर्म इति। नाम सम्बुद्धेरेव तत्र उदाहरणद्वयं दृश्यते इति भावः। कथयति हे चर्मन् हे चर्मेति
हे चर्म इति हे चर्म इति भाष्ये सम्बुद्धौ एव नाम सम्बुद्धिपरतः एव उदाहृतत्वात् तन्मात्र विषयत्वम् अस्य इति भावः। नाम सम्बुद्धौ परतः एव अयं नकारलोपः तत्र उच्यमानः वर्तते विकल्पेन इति, अथवा सम्बुद्धौ नपुंसकानाम् इति यत् तत्र उक्तं तद् नकारलोपविषये एव उच्यमानं वर्तते इति भावः। नाम तन्मात्रविषयत्वमेव तस्य सम्पुङ्कानां क्षन्तव्यः नपुंसकानाम् इति एतावदेव वार्तिकं तत्र दृश्यते। तस्य सम्बुद्धौ एव तत्र विकल्पेन लोपविषयत्वसन्दर्भे चारितार्थ्यम् अथवा तस्य तत्र सङ्गतिर्वा वर्तते इति। अतः तत्र ते उदाहरणद्वयं दृष्ट्वा अत्र च स्पष्टतायै पूर्णतया तत्र स्पष्टता भवतु एतदर्थं सम्बुद्धौ नपुंसकानां न लोपो वा वाच्यः इत्येवं कृत्वा वार्तिकं लिखितवान् ग्रन्थकारः, येन अध्येतॄणां तत्र क्लेशः न स्यात् इति। एवं किल क्षन्तव्यः, एवं किल। अस्तु, ततः कथयति तत्र मूले तावत् रूपद्वयं दत्तं खलु, हे सुपथिन् हे सुपथि इत्येवं रीत्या। अग्रे पुनः कथयति किमपि पश्यामः। न लोपः सुविधि तत्तु अग्रिमः विषयः। ततः पूर्वं कथयति सम्बुद्धेर्लुकालुप्तत्वात् सम्बुद्धिपरत्वाभावात्। सम्बुद्धिः भवति या तस्याः लुकालोपः भवति खलु, वा न वा? तत्र सम्बुद्धौ अपि नकारान्तात् परतः विद्यमानः यः वर्तते सम्बुद्धिसंज्ञकः प्रत्ययः, तस्यापि तदेव नकारान्त नाम हलन्तात् यदि तस्य परत्वं वर्तते तर्हि लुकालोपः प्रकृते तद् स्वमोर्नपुंसकात्। सत्यं सत्यं, स्वमोर्नपुंसकात् इत्यनेनैव तत्रापि लोपः लुक् वक्तव्यः खलु, स च लुकालुप्यते, एवं खलु। कथं सम्बुद्धेर्लुकालुप्तत्वात् सम्बुद्धिपरत्वाभावात्, नाम सम्बुद्धिपरकत्वं न भवति। नङि सम्बुद्ध्योः इति निषेधः प्रवृत्तेः, नङि सम्बुद्ध्योः इत्यस्य निषेधस्य तत्र प्रवृत्तिः न भवति। निषेधः प्रवृत्तेः नित्यं न लोपप्राप्तौ, नाम नित्यतया न लोपप्राप्तः भवति। विकल्पार्थः अयम् आरम्भः। कः आरम्भः? अयं सम्बुद्धौ नपुंसकानां न लोपो वा वाच्यः, एवं खलु। विकल्पार्थः अयम् आरम्भो भवति इत्यत्र कर्तव्यम् अवधानम्। अग्रे उच्यते ननु न लोपपक्षे, एकस्मिन् पक्षे न लोपः भवति, अपरस्मिन् पक्षे न लोपः न भवति खलु। अतएव हे सुपथिन् हे सुपथि इति रूपद्वयं तत्र नपुंसकलिङ्गे श्रूयमाणं वर्तते सम्बोधने। कथयति न लोपपक्षे ह्रस्वस्य गुणः इति सम्बुद्धौ परतः। न लोपः यस्मिन् पक्षे भवति तस्मिन् पक्षे ह्रस्वस्य गुणः इत्यनेन सम्बुद्धौ परतः गुणे कर्तव्ये, नाम तेन गुणः स्यात्, यथा हे हरे इत्यादिषु कुर्मः। कथयति नलुमता इति निषेधस्य अनित्यत्वात्, नाम नलुमताङ्गस्य इति निषेधः न प्रवर्तते। कुतः? अनित्यो भवति। हे वारे हे वारी इतिवत् गुणविकल्पः स्यात्, एवं खलु। तेन हे पथिन् हे पथि हे सुपथिन् हे सुपथि इति रूपद्वयं न स्यात्। हे सुपथिन् हे सुपथे, हे सुपथेति गुणयुक्तमपि एकं रूपं लभ्येत इत्यत आह किमाह न लोपः सुपसर्वसंज्ञातु विधिषु कृति तत्र सिद्धत्वविचारं स्मारयति। इदं समाधानं वयम् अग्रिमपाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। अत्रैव वयं मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च
हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र 39तमः पाठः अथवा 39 पाठः अथवा 39तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।